ओं स्वाहा। शिवाजी ओं स्वाहा। मृत्युञ्जय महारुद्रं त्राहि मम शरणागतं। स्वाहा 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 स्वाहा। ओम नमो भगवते देवाय ओम स्वाहा। ओम कुलदेवताभ्यो नमः स्वाहा। इष्टदेवताभ्यो नमः स्वाहा। ग्रामदेवताभ्यो नमः स्वाहा। वासुदेवताभ्यो नमः स्वाहा। नवदुर्गाय नमः स्वाहा। महाकालीभ्यो नमः स्वाहा। भद्रकालीभ्यो नमः स्वाहा। प्रदीपे नमः स्वाहा। समस्त शिवाय नमः स्वाहा। अग्नाय नमः स्वाहा। विष्णवे नमः स्वाहा। आसुतेभ्यो नमः स्वाहा। कमलासनाय नमः स्वाहा। वसुदेवे नमः स्वाहा। बम्बुराय नमः स्वाहा। ऋग्वेदाय नमः स्वाहा। यजुर्वेदाय नमः स्वाहा। सामवेदाय नमः स्वाहा। अथर्ववेदाय नमः स्वाहा। वसुदेवे नमः स्वाहा। बम्बुराय नमः स्वाहा। वसुदेवे नमः स्वाहा। प्रजापतिभ्यो नमः स्वाहा। विष्णुमाताय नमः स्वाहा। अग्नाय नमः स्वाहा। विद्युद्वे नमः स्वाहा। विद्युदाय नमः स्वाहा। प्रजापतिभ्यो नमः स्वाहा। विद्युद्भ्यो नमः स्वाहा। शान्तिनाम अग्नाय स्वाहा। पाँचजना नमः भन्नु पर्यो, एउटा पुरी एउटा दुईवटा पुरी हाल्नु पर्यो, है।